दशमस्कन्धः अथ द्विपञ्चाशत्तमोऽध्यायः 52nd दशमस्कन्धः अथ द्विपञ्चाशत्तमोऽध्यायः 52nd chapter from श्लोका 1 श्रीशुक उवाच सोऽनुगृहीतुन्द्र कृष्णेन इक्ष्वाकुनन्दनः परिक्रम्य सन्नम्य निश्चक्रामगुहामुखात् शुल्लकान्मर्त्यान् पशून् वीरुध्वनस्पतीन् मत्वा कलियुगं प्राप्तं जगामदिशमुत्तरा श्रद्धायुतो धीरः निस्सङ्गो मुक्तसंशयः आधाय मनः कृष्णे प्राविशद्गन्धमादनम् आश्रममासाद्य नरनारायणालयम् द्वन्द्वसहस्रान्तः तपसा आराधयद्हरिम् भगवान् पुनराव्रज्य पुरी यवनवेष्टिता म्लेच्छबलं निन्ये तदीयं द्वारकां धनम् नीयमाने धने गोपिः
ऋभिश्च अच्युतचोदितैः मागधामजरासन्दः त्रयोविंशत्यनीकपः गर्भसंमृत्युसैन्यस्य माधवौ चेष्टामापन्नो राजन् दुद्रुवतुल्युतम् वित्तं प्रचुरम् अभीतौ भीरुभीतवत् पद्मपलाशाभ्यां शेरतुर्बहुयोजनम् मानौ तौ दृष्ट्वा मागधः प्रहसन् बली भद्रतानीकैरीशयोरप्रमाणवित् दूरं संश्रान्तौ तुङ्गारुहतां गिरिम् प्रवर्तनाख्यं भगवान् इत्यदा यत्र वर्षति लीनौ आज्ञाय न अधिगम्य पदं नृप गिरिमेधोभिः समन्तात् अग्निमुत्सृजन्
तटोत्पत्यतरमानतटादुभौ दशैकयोजनो तुङ्गानि पेतु दददो भुवि अलक्षमानो रिपुना सानुगेन यदुत्तमम् पुनरायातु समुद्रपरिखां नृप दग्धौ इति मृषमन्वानो बलकेशभौ कृष्य सुमहत् मगधान् मागधो ययो अमर्ताधिपति श्रीमान्वतो रेवती सुता ब्रह्मणा चोदितः प्रादबलायेति पुरोदितम् भगवानपि गोविन्द उपये मे कुरुद्वः भीष्मकसुतां श्रियो मात्रां स्वयंवरे तरसाराज्ञः साल्वादि चैद्यपक्षगान् सर्वलोकानां तार्क्ष्यः पुत्रस्तु धामिव
राजोवाच भगवान् भीष्मकसुतां रुक्मिणीमुचिरानना राक्षसेन विधाने वयेम इति श्रुतम् श्रोतुमिच्छामि कृष्णस्य अमिततेजसः मागधशाल्वान् जित्वा कन्यामुपाहरत् कृष्ण कथा पुण्या माध्वीलोकमलापः श्रुतज्ञो नित्यनूतनाः राजासीत् भीष्मको नाम विदर्भाधिपतिर्महान् पंचा भवन् पुत्रा कन्येका च वरानना व्यग्रजो रुक्मरतो रुक्मबाहुरनन्तरः रुक्मकेशो रुक्ममान्ये रुक्मिण्येषां स्वसा सती
गुणश्रियः त्रिभुवनगते दीयमानाः तं मेने सदृशं पतिम् बुद्धिलक्षण औदार्य रूपशील गुणाश्रय च सदृशी भार्यां समुद्बोधुं मनोदधे बन्धूनामिच्छतां दातुं कृष्णाय भगिनीं नृप निवार्य कृष्णद्विडरुक्मीशैद्यममन्यत